सुदर्शनकवचम्। अस्य श्रीसुदर्शनकवचमहामन्त्रस्य नारायणऋषिः श्रीसुदर्शनो देवता। गायत्री छन्दः। दुष्टं दारयतीतकीलकं हनहनद्विष इति बीजं सर्वशत्रुक्षयार्थे सुदर्शनस्तोत्रपाठे विनियोगः। ध्यानं सुदर्शनं महावेगं गोविन्दस्य प्रियायुधं ज्वलत्पावकसङ्काशं सर्वशत्रुविनाशनं कृष्णप्राप्तिकरं शश्वत् भक्तानां भयभञ्जनं सङ्ग्रामे जयदं तस्मात् ध्यायेदेवं सुदर्शनम्। अथ कवचम्। सुदर्शनमहामन्त्रं वल्लभेन प्रकाशितं वैष्णवानां हि रक्षार्थं वैष्णवानां हिताय च यन्त्रमध्ये निरूप्यञ्च चक्रकारञ्च लिख्यते। उत्तरागर्भरक्षी च परीक्षितहिते रतः ब्रह्मास्त्रवारणं चैव भक्तानां भयनाशनम् वधञ्च दुष्टदैत्यानां खण्डं च कारकः वैष्णवानां हितार्थाय चक्रं धारयते हरिः। पीताम्बरः परब्रह्म वनमाली गदाधरः कोटिकन्धर्पलावण्यो गोपीनां प्राणदायकः श्रीवल्लभः कृपानाथो गिरीन्द्रः शत्रुमर्दनः दावाग्निदर्पहर्ता च गोपीभयनिवारकः गोपालो गोपकन्याभिस्समावृतोऽधितिष्ठते विद्वज्जनप्रकाशी च रामकृष्णजगन्मयः गोपिकाशताकीर्णो वेणुवादनतत्परः कामरूपी कलावांश्च कामिनां कामदो विभुः मन्मथो मथुरानाथो माधवो मकरध्वजः श्रीधरः श्रीकरः श्रीशः श्रीनिवासः सताङ्गतिः भूतिशो भूतिदो विष्णुर्भूधरो भूतभावनः सर्वदुःखहरो वीरो दुष्टदानवनाशनः श्रीनृसिंहो महाविष्णुः महादित्यश्च तेजसः वादिनां दयया नित्यं प्रणवो ज्योतिरूपकः भानुकोटिप्रकाशी च निश्चितार्थस्वरूपकः भक्तप्रियः पद्मनेत्रो भक्तानां वाञ्छितप्रदः हृदि कृष्णो मुखे कृष्णो नेत्रे कृष्णस्वरूपकः भक्तिप्रियश्च श्रीकृष्णः सर्वं कृष्णमयं जगत् कालमृत्योर्यमाहूतो भूतप्रेतो न दृश्यते पिशाचा राक्षसाश्चैव हृदि रोगाश्च दारुणाः भूचराख्येच्छराः सर्वे डाकिनी शाकिनी तथा नाटकञ्चेटकञ्चैव छलञ्छिद्रन्न दृश्यते अकाले मरणं तस्य शोकदुःखन्न लभ्यते सर्वविघ्नाः क्षयं यान्ति रक्ष मां गोपिकाप्रिय भयं दावाग्निचोराणां विग्रहे राजसङ्कटे व्यालव्याघ्रमहाशत्रु वैरिबन्धो न लभ्यते आदिव्याधिहरं चैव ग्रहपीडाविनाशनं सङ्ग्रामे च जयं तस्मात् ध्यायेदेवं सुदर्शनम्। इमान् 17 श्लोकान् यन्त्रमध्ये लिखेतु यः वंशवृद्धिर्भवेत् तस्य श्रोता च फलमाप्नुयात्। सुदर्शनमिदं यन्त्रं लभते जयमङ्गलं सर्वपापहरं कृष्ण
त्वामहं शरणं गतः इति श्रीमद्वल्लभाचार्यचरणविरचितं श्रीसुदर्शनकवचम्।